कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपास्त्रीपरिवेष्टितो विजयते गोपालचूडामणि अस्ति स्वस्तरणीकराग्रविगलत् कल्पप्रसूनाप्लुतम् वस्तो प्रस्तुत वेणुनादलहरे निर्वाणनिर्व्याकुलं शस्त्रनिबद्धनी विविलसत् गोपीसहस्रावृतं हस्तन्यस्तनतापवर्गमखिलो दारुं किशोराकृतिः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत माहात्म्यं कृष्णं नारायणं वन्दे कृष्णं वन्दे प्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे प्रथाश्रुतम्। अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यप्रव्रजन्तमनुपेतिमपेति कृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तर्भोभिनेदो तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनामभिवाद्य महामतिं कथामतरसस्वाद कुशलः शौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभा श्रोताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिराशश्च वैष्णवे क्रियते कथम्। ये घोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य स्वस्यैव शोधने किं परायणम्। श्रेयसं यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शाश्वत साधनं तद्वदधुना। चिन्तामणिर्लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुप्रीतो वैकुण्ठं योगिदुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते ते रतो भक्ति विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं भेविदास्यामि सावधानतया शृणु। कालव्यालमुखग्रास त्रासनिर्णासहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्माद् परं किञ्चन मनः शुध्यन्ति न विद्यते। जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षते कथा वक्तुं सभायां संस्थिते सुखे। सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वाकार्यकुशलाः सुराः। कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयताम्। प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्।
क्वा सुधा क्वा कथा लोके क्व काचः क्वा मणिर्महान् ब्रह्मरातो विचार्यैवं यदा तदा देवान् जहासः अभक्तास्तांश्च विज्ञाय नाददौ सा कथाव्रतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षं तथा वीक्ष पुराधातापि विस्मितः सत्यं लोके तुलां बद्ध्वा तोलयत् साधनान्यजः लघून्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणा सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भागवतं कलो पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन श्रुतं चैत सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धा श्रुतमेतत् सुरर्षिणा सप्ताह श्रवणविधिः कुमारस्तस्य भाषितः शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिश्रवेः कुतः प्रीतिः संयोगः कुत्र तैषः श्रोत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत् प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारो ऋषयो मलाः सत्सङ्गार्थं समायाता ददृशुस्तत्र नारदं कुमाराऊचु कथं ब्रह्मर्दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं नारद उवाच अहं तु पृथिवीव्यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यं कुत्रचिच्छर्म मनस्सन्तोषकारकं कलिना धर्ममित्रेण धैर्यं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरणो जीवा बराकाः कूटभाषिणा मन्दासु मन्दमतयो मन्दभाग्याः भद्रताः पाखण्डनिरताः शान्तो विरक्ताः सपरिग्रहाः तरुणी प्रभुता गेहे श्यालको बुद्धिदायकः कन्या विक्रयणो लोभात् दम्पतीनां च कल्कनम् आश्रमा यवनैरोद्धा तीर्थानि सरितस्तथा देवता यत्नान्यत्र दुष्टर्नष्टानि भोरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदा वा नलिनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलाविह एवं पश्यन् कलिर्दोषान् पर्यटन्यभवीनहं यामुनं तटमापन्नो यत्र लीला हरेरभूत् तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निखण्डा खिन्नमानसा वृद्धो द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनो शुश्रूषन्ति प्रबोधन्ते रोदति चातयो पुरः
दश भिक्षुनिरीक्षन्ति रक्षितारं निजं वपुः बीज्यमान शतस्त्रीभिर्बोध्यमान मुहुर्मुहुः दृष्ट्वा दूरात् गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला बिह्वला च ब्रवीद्वचः बालोवाच भो भोः साधु क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहरं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच कासितं का विमोचन्म नार्यः का पद्मलोचना वद देवि सविस्तारं स्वस्य दुःखस्य कारणं बालोवाच अहं भक्तिरिति ख्याता इमौ मे तनयो मतो ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्या सरितश्चेमा मतसेवार्थं समागताः तथापि न च मे श्रेयः सेवितायाः सुरैरपि इदानीं शृणु मद्वार्तां सञ्चितस्तुं तपोधन सञ्चितस्तुं तपोधन वार्ता मे वित्ताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडेशाहं वृद्धिं कर्णाटके गता क्वचित् क्वचित् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलिर्योगात् पाखण्डैः खण्डिताङ्गकाः दुर्बलाहं चिरं याता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेन स्वरूपिणी जाताहं युवती सम्यक् पृष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्चितः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतो वृद्धा विमौ कुतः त्रयाणां सहचारित्वात् वैपरीत्यं कुतः स्थितं घटते जरठा माता तरणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगनिधे धीमान् कारणं चात्रं किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्त्वानघे न विषादस्त्वया कार्यो हरिशं ते करिष्यति सूत उवाच क्षणमात्रेण तज ज्ञात्वा वाक्यमूचे मुनीश्वरः नारद उवाच शृणुष्व वहिता बाले युगोऽयं दारुणः कलिः तेन लुप्ता सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते साष्टदुष्कर्मकारिणः इह सन्तो विसीदन्ति प्रहृष्यन्ति श्रुतिसाधवः दत्ते धैर्यं तु यो धीमान् साधीरः पण्डितोऽथवा अस्पृश्यान् बलोकेयं शेषभारकरीधरा वर्षे वर्षे क्रमाज्जाता मङ्गलं न प्रदृश्यते न त्वामपि सुतैः साकं को अपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगा पुनस्त्वं तरुणी नवा धनं धन्यं वृन्दावनं तेन भक्तिर्नृत्यति यत्र च अत्रैमो ग्राहकाभावान् जरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसक्तुर्मन्मृते अनयोः भक्तिर्उवाच कथं परीक्षिता राज्ञा स्थापितो राशुचिः कलिः प्रवृत्तौ तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्य धर्मा कथमीक्षते इमं मे संशयं छिन्दी
त्वद्वाचा सुखितास्म्यहं। नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणं कुरु। सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति। यदा मुकुन्दो भगवान् स्वां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः। दृष्टो दिग्विजयैराज्ञा दीनवत्सरणं गतः। नामया मारणीयोऽयं सारंग इव सारभुक। यत् फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभ्यते सम्यक् लोके स्वकीर्तनात्। एकाकारं कलिं दृष्ट्वा सारवत् सारनीरसं विष्णुरात् स्थापितवान् कलिजानाम सुखाय च। कुकर्माचरणात् सारः सर्वतो निर्गतो धुरा। पदार्थाः सरसता भूमौ बीजहीनास्तु सा यथा। विप्रैर्भागवती वार्ता गेहे गेहे जने जने। कारिता कणलोभेन कथा सारस्ततो गतः। अत्युग्रभूरिकर्माणो नास्तिकारौरवाजनाः ते अपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः। काम क्रोध महालोभ तृष्णा व्याकुलचेतसः ते अपि तिष्ठन्ति तपसि तपः सारस्ततो गतः। मनसाश्च जया लोभात् पाखण्डा संश्रयात् शास्त्रानभ्यासनाच्चैव ध्यानयोगफलं गतं। पंडितास्तु फलत्रेण रमन्ते महिषा इव। पुत्रस्योत्पादने दक्षा न दक्षा मुक्तिसाधने। नहि वैष्णवता कुत्र संप्रदाय पुरःसरा। एवं प्रलयतां पत्प्राप्तो वस्तुसारः स्थले स्थले। अयं त्रियुगधर्मो हि वर्तते कस्य दूषणम्। आतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः। सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता। भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक। भक्तिरुवाच सुरर्षि त्वं हि धन्योऽसि मद्भाग्येन समागतः। साधूनां दर्शनं लोके सर्वसिद्धिकरं परं। जयति जगति मायां यस्य कायाधवस्ते। वचन रचनमेकं केवलं चाकलय्य। ध्रुवपदिमपि यातो यत्कृपातो ध्रुवोऽयं। सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्तिरस संवाद प्रथमो नाम श्री वृंदावन विहारिणे नमः।